तद्दोगाय सुते सचाये पुरुहूताय सत्त्वाने पुरुहूता या सात्वानाये शय्यत गौवावो वा नाशा कायिनो हारे तद्दोगाय सुते सचाये पुरुहूताय सत्त्वनाहै शय्यद्गावे ऐहो हायि नाशा कायिना औहो वा ई हाउ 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 आहज्यादोहम् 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 मूर्धानन्दाय वारतिं पृथिव्याः वैश्वानरां ऋताः जादामग्निं काविं सम्राज्यामति छिञ्जनानाम् आसन्नः पात्रा अञ्जन यन्ता देवाः हाउ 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 आहज्यादोहम् आहज्यादोहम् आहज्यादो हाउ वा ये आज्यदोहम् ये आज्यदोहम् ये आज्यदोहम् हाउ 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 हिं चीदोहम् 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 मूर्धानन्दाय वारतिं पृथिव्याः वैश्वानरां ऋताः जातामग्निं काविं सम्राज्यामति छिञ्जनानाम् आसन्नः पात्रा अञ्जन यन्ता देवाः हाउ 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 हिं चीदोहम् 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 वा ई हाउ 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 च्योहम् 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 मूर्धानन्दाय वारतिं पृथिव्याः वैश्वानरां ऋताः जादामग्निं काविं सम्राज्यामति छिञ्जनानाम् आसन्नः पात्रा अञ्जन यन्ता देवाः हाउ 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 च्योहम् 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 वा ये ऋतम् अधिपताय मित्रावताय क्षत्रावताय स्वपताय धनपताय मन्युना वृत्राः सूर्येण स्वरा यज्ञेन माघवाः दक्षिणास्य प्रिया तानो राज्ञा विशन्दाधार वृषभस्त्वष्टा वृत्रेण शचीपादिरण्येन गयः पृथिव्या
पृथिवीशादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः अन्तरिक्षसादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः पृथिवीशादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः अप्सुषादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः दिक्षुषादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः आशासादः स्ततेभ्यो वो देवा देवेभ्यो नमः आवज्यामि वाधन्वानो विदेमन्युन्नायाः मसिमृढतान्नजिह अस्माभ्यम् इडाभा इदं विश्वं भूतं यो अधिपताय मित्रावताय क्षत्रावताय स्वपताय धनवताय नमः उत्तादिभ्यश्चोत्तन्वानेभ्यश्च नमो निषङ्गेभ्यश्च विहितेभ्यश्च नमोऽस्यभ्यश्च प्रतीतधानेभ्यश्च नमः प्राविद्यभ्यश्च प्रव्यादिभ्यश्च नमः सराभ्यश्च सादिभ्यश्च नमः श्रीतेभ्यश्च स्वारिभ्यश्च नमस्तिष्ठभ्यश्च पातिष्ठभ्यश्च नमो याते च वियते च नमः पाते च विपाताय च अवज्यामि वाधन्वानो विदेमन्युन्नायाः मसिमृढतान्नजिह अस्माभ्यम् इडाभा इदं विश्वं भूतं यो नामः अधिपताय मित्रावताय क्षत्रावताय स्वपताय धनपताय नमः मन्युना वृत्रः सूर्येण स्वराध्यग्नेन माघवा दक्षिणास्य प्रियाः तनोराज्ञा विषन्धाधार वृषभस्पष्टा वृत्रेण शचीपादिरण्येन गयः पृथिव्यासृणीकोऽग्निना विश्वं भूतमभ्याभवो वायुना विश्वा प्राजापव्यापपथा वषट्कारेण दभा सोमेन सोमापासमित्या परमेष्ठिः ये देवा देवाः दिविषादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः अन्तरिक्षसादः स्ततेभ्यो वो देवा देवेभ्यो नमः ये देवा देवाः नमः आविद्वाशुरणो नमो वा आदब्धाय वधेन वहीशाः नमस्य जगतः सुवादृशा आयिषाः नमः इन्द्राः तास्तोषा ओ वा
सहिया अद्य दष्टधासाङ्गो
श्रीपादस्यामृतन्दायिवी ओहो वा So amazing with some Samvedam.
We are so fortunate that we have in-house Rugvedi Ganapatis in this temple. All our temple priests are Rugvedi Ganapatis, so we are so fortunate for that. So I request them, let's have some Rugveda Parayana, then we will do the congratulations. Thank you. Om Shri Gurubhyo Namaha. Hare Om Esha Devo Amatya Parnavir Abhitrona Esha Devo Vivakrato Deparanam Siddhavati Pavamano Adapya Esha Devo Vipanyave Pavamana Rudayupi Harirvajaya Majjade Esha Vishwadivaryasuro Yannivasatpari Pavamanasya Shasade Esha Devo Rataryadi Pavamano Dashasyade Avishpranodi Madhvanam Esha Viprayena Vishto Devo Vigahare Dadhadratnani Dashushe Esha Dhim Vidavati Dhipalanam Siddharaya Pavamanakkanikkadara Esha Dhimam Vyasaranam Sasvataha Pavamanaspatbharaha Esha Pratyena Janmana Devo Devebhyas Sutaha Hare Pavitve Arshade Esha Vasya Vagaurato Jnano Janayandisha Dharaya Bhavate Sutaha Sanata Somate Shita Pavamana Maheshwaraha Madhano Vasya Sankuri Sanajo Nisanat Swam Vishwana Soma Somagan Athano Vasya Saskruti Sanadaksha Mudakrato Apasoma Mrutho Jayi Athano Vasya Saskruti Pavitana Punitana Soma Mitraya Patave Athano Vasya Saskruti Vam Suryena Abhajata Vakrattvata Bhotibihi Athano Vasya Saskruti Tavakrattvata Bhotibhirjo Pashyema Suryam Athano Vasya Saskruti Abhyarshasvayuta Somat Vivarhasam Rayim Athano Vasya Saskruti Abhya Arshana Vachuto Rayim Samatsu Sasayihi Athano Vasya Saskruti Vanyatnera Viruthan Pavamana Vidharmani Athano Vasya Saskruti Rayinnaschitramashvinamindo Vishvayumabhara Athano Vasya Saskruti Samitho Vishvataspade Pavamano Virajati Prenan Vrushaganikkradata Tanuna Bhat Pavamana Shringe Shishano Arshati Antarikshe Nararajata Iranyah Pavamano Rayirvirajati Tyuman Madhodhara Abhirojasa Barhe Prachina Mojasa Pavamanas Pranan Harihi
वयुः अभ्यो वारेष्वस्मयुः अभित्यं मध्यं मदमिन्दमिन्द्र इति क्षरा अभिवाजिनो अर्वतः अभित्यं पूर्व्यं मदं सुवानो अर्षपवित्रः अभिवाचमुतश्रवः अनुद्रप्सा स इन्द्रव आपोनं प्रवसासरन् पुनाना इन्द्रमाशता यमत्यमिव वाजिनं व्रजन्ति योषणो दश वने क्रीडन्तमद्यविं सङ्गोऽर्वषणं रसम्मदाय देववीतये सुतम्बराय संसृज देवो देवाय नारयेन्द्राय पवते सुतः वयोजनस्य पीपयत् आत्मा यज्ञस्य ब्रह्म्या सुष्वाणः पवते सुतः प्रतन्निवातिकाव्यम् एवा पुनान इन्द्रयुर्मदं मदिष्ठ वीतये चिद्ददिशे गिरः असरग्रमिन्दवः पथा धर्मन् रथस्य सुश्रियाः विधाना अस्य योजनं प्रभाता मध्वो अग्र्यो महीरपो विगाहते हविर्हविष्वन्द्याः प्रयुजो वाचो अग्र्यो वृषावचक्रधध्वने सद्माभिसत्यो अध्वरः परियत्काव्या कविर्ब्रह्मणावसा नो अर्षति सर्वादीति शासते पवमानो अभिस्पृधो विशो राजेव सीदति यदि मृण्वन्ति वेधसाः अभ्यो वारे परिप्रियो हरिर्वनेषु सीदति देवो मनुष्यते मते सभायुमिन्द्रमश्विना साकं मदेन गच्छति रणायो अस्य धर्मभिः आमित्रावरुणाभगं मध्वः पवन्त कूर्मयाः विधाना अस्य शक्मभिः अस्मभ्यं रोदसी रयं मध्वो वाजस्य सातये श्रवो वसो हि सज्जितम् ॐ स्वस्ति गायत्री वासन्ती गायत्र्यै गायत्र्यै वासन्ती गायत्री
गायत्री वासन्ति गायत्र्यै वासन्ति गायत्र्यै गायत्र्यै वासन्ति वासन्ति गायत्र्यै गायत्रं गायत्रं गायत्र्यै वासन्ति वासन्ति गायत्र्यै गायत्रं गायत्र्यै गायत्रं गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रात् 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 गायत्रं गायत्रं गायत्रादुपागं शुरुपागं शुर्गायत्रात् गायत्रं गायत्रं गायत्रादुपागं गायत्रादुपागं शुरुपागं शुर्गायत्रात् गायत्रादुपागं शुरुपागं शोरुपागं शोरुपागं शुर्गायत्रात् गायत्रादुपागं शुरुपागं शोरुपागं शुरुपागं शोरुपागं शोरुपागं शुरुपागं शुरुपागं शोरुपागं शोरुपागं शुरुपागं शुरुपागं शोस्त्रिवृद्धागं शुरुत्युपागं शोरुपागं शोस्त्रिवृद्धिवृद्धागं शोरुपागं शोस्त्रिवृद्धिवृद्धास्त्रिवृद्धास्त्रिवृद्धागं शोरुपागं शोस्त्रिवृद्धिवृद्धाः शोरित्युपागं प्रजापति गृहीतया